शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाम्बो नासिकां रक्षेत् कर्णं मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभुः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घौ मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणाम् पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्।